श्रीगणेशाष्टकं व्यासकृतं गणपतिपरिवारं चारुकेयूरहारं गिरिधरवरसारं योगिनीचक्रचारं भवभयपरिहारं दुःखदारिद्र्यदूरं गणपतिमभिवन्दे वक्रतुण्डावतारं गणपतिमभिवन्दे वक्रतुण्डावतारम् अखिलमलविनाशं पाणिनाकस्तपासं कनकगिरिनिकासं सूर्यकोटिप्रकाशं भज भवगिरिनाशं मालतीतीरवासं गणपतिमभिवन्दे मानसे राजहंसम् विविधमणिमयूखैः शोभमानं विदूरैः कनकरचितचित्रं कण्ठदेशे विचित्रं ददति विमलहारं सर्वदा यत्नसारं गणपतिमभिवन्दे वक्रतुण्डावतारम् दुरिदगजममन्दं वारुणीं चैव वेदं विदितमखिलनादं नृत्यमानन्दकन्दं ददति शिशुवक्त्रं चाङ्कुशं यो विशेषं गणपतिमभिवन्दे सर्वदानन्दकन्दम् त्रिनयनयुतफाले शोभमाने विशाले मुकुटमणिसुढाले मौक्तिकानां च जाले धवलकुसुममाले यस्य शीर्षनस्सताले गणपतिमभिवन्दे सर्वदा चक्रपाणिम् वपुषि महति रूपं पीठमादौ सुदीपं तदुपरि रसकोणं तस्य सोध्वं त्रिकोणं गजमितदलपद्मं संस्थितं चारुसद्मं गणपतिमभिवन्दे कल्पवृक्षस्य वृन्दे वरदविसदसस्तं दक्षिणं यस्य हस्तं सदयमभयतं तं चिन्तये चित्तसंस्थं सबलकुटिलशुण्डं चैकतुण्डं दिवितुण्डं गणपतिमभिवन्दे सर्वदा वक्रतुण्डं गणपतिमभिवन्दे सर्वदा वक्रतुण्डम् कल्पद्रुमादः स्थितकामधेनुं चिन्तामणिं दक्षिणपाणिशुण्डं बिभ्राणमद्यद्भुतचित्ररूपं यः पूजयेत्तस्य समस्तसिद्धिः व्यासाष्टकमिदं पुण्यं गणेशस्तवनं निरुणां पठतां दुःखनाशाय विद्यां सश्रियमश्नुते इति श्रीपद्मपुराणे उत्तरखण्डे व्यासविरचितं गणेशाष्टकम्।